देवास्तानि धर्माणि वर्तमान्यासन्नः ते अनागं वैमानः स्वचन्तु यत्र पूर्वे साध्या सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ कात्यायनै च विद्महे कन्याकुमारै च धीमहि तन्नो शक्तिः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ पवनपुत्राय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात्। नानासुगन्धिपुष्पाणि यथा कलवाणि च पुष्पाञ्जलिं